श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः हरिः ॐ अथ श्रीवाराही अनुग्रहाष्टकम् ईश्वर उवाच मातजगद्रचनाटकसूत्रधारत्वद्रूपमाकलयितुं परमार्थतोऽयम् ईशोऽप्यमीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गृणतस्तव लोकतुण्डे आडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधीर्यतो यत् त्वन्नाम संस्मृतिरियन्ननु न स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदयात् उदितस्फुटरो महर्षः मातर्नमामि सुदिनानि सदेत्यमुन्त्वा अभ्यर्थयेऽर्थमिति पूरैता दयालो इन्द्रेन्दुमौलिविधिकेशवमौलिरत्न रोचयोज्वलितपादसरोजयुग्मे चेतो मम सदा प्रतिबिम्बिता त्वं भूया भवानि भवनाशिनि भावये त्वां लीलोद्धृतक्षितितलस्य वराहमूर्तेर्वाराहमूर्तिरखिलार्थकरी त्वमेव प्रालेयरश्मिसुकलोल्लसितावतं त्वं देवि वामतनुभागहरा हरस्य त्वामम्बतप्तकनकोज्वलकान्तिमन्तर्ये चिन्तयन्ति युवतीतनु मागलान्तां त्रिनयनां वरपोत्रवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य यस्य मातर्मोक्षोऽपि यस्य न सतो गणनामुपैति देवासुरोरगनृपूजितपादपीठः कस्याश्रियस्सखलु भाज नतान्न धत्ते हिन्दुष्करन् त्वयि मनोविषयं गतायां हिन्दुर्लभं त्वयि विधानुवदर्चितायाम् दुर्भरं सकृत् सकृत्स्मृतिमागतायां किं दुर्जयन्त्वयि कृतस्तुतिवादपुंसाम् इति श्रीवाराह्यनुग्रहाष्टकं हरिः ॐ तत्सत्